अथ दुर्गासूक्तम् ॐ श्रीगुरुभ्यो नमः हरिः ॐ ॐ जातवेदसे सु नवामसोममराति यतो नितःतिवेतः सनपरसरिदुर्गानि विश्वात् नावेव सिन्धुं दुरितात्यग्निः ग्निवर्णान्तपसाज्ज्वलन्तीं वैरोचनीं कर्मफले जुजुष्टा आं दुर्गान् देवी गुं शरणमहं प्रबध्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् भिरति दुर्गाणि विश्वा ऊश्च पृथिवी बहुलामवा उर्वा भवा स्तोकायतनयायशय्यो विश्वानिनो दुर्गहा जातवेदः सिन्धन्न नावा दुरितादिपर्षे अग्ने अत्मनसागृणानो अस्माकं द्योद्यविता पृतनाचिदगुंसगमाणमुग्रमग्निहुङ्गुवेमपरमासदस्तात् षणः परसद्दुर्गाणि विश्वा क्षामद्येवो अधितुदितात्यग्निः प्रृत्नोऽसि गमीढ्योऽस्त्वरे सदनाश्च होतानव्यः सतश्चे स्वाञ्चा आग्ने तनुवं विप्रयः स्वाप्म्यभ्यञ्चदश्च गोभिर्जुष्टमयिजो निजस्तन्तवे ऐन्द्रविष्णो रणसञ्चरेम नाकस्य पृष्ठमभिसंवसानो नो वैष्टवीं लोक इहमादयन्तां कार्त्यायणाय विद्महे कन्यकुमारि धीमहि तनोंो दुर्गी प्रचोदया आते शांति शांति हरि ओम शान्ति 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 शान्ति